श्री स्वामी समर्थ जय जय स्वामी समर्थ. अवधूत चिंतन श्री गुरुदेव दत्त. दत्त जयंतीच्या दिवशी गुरुदेव दत्तांचा अत्यंत शक्तिशाली मंत्र श्री दत्त गायत्री मंत्र. या मंत्राचं शक्य होईल तितकं पठन श्रवण अवश्य करा. ओम दिगंबराय विद्महे अत्रिसूताय धीमहि तन्नो दत्तः प्रचोदयात्. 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 ओम दिगंबराय विद्महे अत्रिसूताय धीमहि तन्नो दत्तः प्रचोदयात्.
ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। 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 ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्।
ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिसूताय धीमहि तन्नः दत्तः प्रचोदयात्। ॐ दिगम्बराय